ॐ श्री गुरुभ्यो नमः। हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं सदुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितचङ्गचक्रकौमोदगे सरसिजः करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकम् श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात् बोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावत्पादि साक्षात् गुरुपवनपुरे सन्दभाख्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलभ्ये यदन्यते तन्वा वाचादिया वा भजति पदजनशुक्रतैव स्फुटेयम्। एते तावत् वयन्तु स्थिरतरमनसा विश्वपीठापहत्यै नित्येषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वं यत्तत्पराप्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्तेव पुरिति बहु सद्ब्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यदच्चादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्ताबले सुभगदमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा तस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलस्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामि क्षणाख्याम् तेनो तेनैवो वेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्यासं शुद्धमंसं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिम विपवैव विपवाकुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रप्ताराधरललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनधृसां पूर्णपुण्यावतारम् लक्ष्मीनित्यङ्गलीलानिलयनममृतस्यन्दसन्दोहमन्तः सञ्चिन्तकानां वपुरनुकलये मारुताकारनाथ कष्टादे सृष्टिचेष्टा बहुतर भवकेदावः जीवभाजा इत्येवं पूर्वमालोचितमजितमया नैव मत्याभिजाने नो चेज्जीवा कथौ वा मधुरमिदत्वं वपुच्चित्रशास्त्रं नेत्रैः च पीत्वा परमसुधां बोधिभूरेरमेरन्
नम्राणां सन्निधत्ते सततमपि पुरस्तैरनप्यर्थितान् कामदस्त्रं विदरति परमानन्द सान्द्राङ्गदिं च दित्तं निःशेषलभ्यो निरवधिकबलपारिजातो करे त्वं क्षूत्रं तं शक्रवाणी द्रुमम् अभिलषितव्यक्तमाद्यव्रजोऽयम् कारुण्यात् काममन्यं तदधि खलु परे स्वात्मदस्त्वं विशेषाम् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽभीश्वरस्त्वम् तच्चैरारमन्ति प्रतिपतमधुरे सेदना स्फीतभाग्याः त्वं रामये वेद्यतुलगुणगणाधार सौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यतो निःस्पृहैत्सोपगीतम् अङ्गासङ्घा सदा श्रीरखिलवितसिद्धत्वाभिते सङ्गवार्ता तत्त्वाधाघारवासिन्मुरर भगवत्शब्दमुत्स्रा मुख्याचरो योऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्धतिलक प्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्त्रहसितोल्लासं सुनासापुटम् मगराभकुण्डलयुगं गण्डोज्ज्वलत्केस्तु कौस्तुभम् तत्रूपौ वनमाल्यहारपटलश्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गित श्रीमद्बाहु चतुष्कज्जङ्गतगता चङ्कारी पङ्केरुहाम् काञ्चिन् काञ्चन काञ्चिलाचितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजं श्रुतिपदां मूर्तिं तवातिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिदानतोऽपि मधुरं माधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाच्चर्यतोऽप्यर्चं भुवनेन कस्य कुतुकं पुष्णादि विष्णो विभो तत्ताधृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यापदकष्टमच्युत विभो त्वत्रूपमानोज्ञक प्रेमस्थैर्यमदा च पालद्भवात् फलात् चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयकहृतैर्वेयं वरेष्वस्तिरे स्वस्तिरेद्यस्मिन्नन्यतपि प्रमाणमधुना लक्ष्म्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव तयिनः प्रस्तावदत्तादरा एवं भूतमनोज्ञदानवसुता निश्यं दसन्दोहनं त्वत्रूपं परचित्रसायनमयं चेतोहरं शृण्वतां सत्यप्रेरयते मतिं मदयते रोमाञ्जयत्सङ्गकम् अङ्गकम् यासिञ्चत्यपि शीतबाष्पविसरैः
विचित्रैरानन्दमूर्च्छोद्भवैः एवं भूतदया देवं भूतदयाभिद सॉरी एवं भूतदया हि भक्त्यभिहितो योगश्च योगत्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्क्रियते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लब्ध्या रमावल्लभम् निष्कामं नियतस्वधर्मशरणं यत्कर्म योगापितं तद्धूरेद्फलयौ तप्नौ निषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुःखमदरं सिद्धस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसि श्रेयसि अत्यायासकरासि कर्मपटलानि आचार्य निर्जन्मलाः भूदे भक्तिपते तवापि उचिता दामायान्ति किं तावताः क्लिष्टवादर्गपते परं तव वपुर्ब्रह्माख्यमन्ये पुनः सिद्धार्थ सिद्धात्रत्वं ऋते विचिन्त्य बहुभिः सिद्ध्यन्ते जन्मान्तरैः तद्भक्तिस्तु कदा रसामृतजरीर्निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सत्यसिद्धिकरी च यत्मयि विभो चैवास्तु मे त्वत्पद प्रेम प्रौढिरसात्रधा धृतधरं वातालयादीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तु नामानि प्रथमभरो सिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकदाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसभरोऽपि अनासक्तं चित्तं भवति पदविष्णोरुतत गुरुपतयां भगवद्पादाम्बोजस्मरणरसिको नाम निलहान् अहं कायं कुकसन विवत्स्यामि विजने नृपाते जाता चेत् किमिव न हि लप्यन्दनुपृतां मदीयक्लेशौकप्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिजमयि शोकाभिविरहिता भवद्भक्ता मुक्ता सुदगदिमसक्ता विदतते मुनिप्रौढारूढा मुनिप्रौढारूढा जगति खलु कूढात्मकतयः भवद्भदाम्बोजस्मरण विरुजो नारदमुखाः चरन्ति सस्वैरं सतत परिनिर्पादपरचेत् सदानन्दाद्वैतप्रसर परिमग्ना किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौ न खलु हृदि सन्देहकणिका न चेद्व्यासः
तस्योक्तिस्नवच वचनम् नैकमवचो भवेन्विद्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरादत्पुनरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनत्सान्ते स्वान्ते विमलपरिबोधोदवमिलन् महानन्दाद्वैदं दिशदि किमतिप्राप्स्यामपरम् विधूय क्लेशान्मे गुरुचरणयुग्मं त्रिधरसं भवत्येत्रप्राप्तौ करमपि च ते भूजनविदौ भवन्मूर्त्यालोके नयमनते पादतुलसी परिक्राणे क्राणं श्रवणमपि ते चारुचरिते पर प्रबुधादिव्याधिप्रसवचलिते मामकहृति त्वदीयं तत्रूपं परमरचचित्रूपमुदीयात् उदञ्चत् रोमाञ्चो कलितबहुहृच्चाश्रुनिवहो यदा विस्मर्यासं नृपसमपीडापरियवान् मरुत्केहाधीसत्त्वयि खलु पराञ्चोद्विसुखिनो भवद्स्नेही सोऽप्यं सुबहु परितप्ये च किमितम् अकीर्तिस्ते मा भूद्वरदकटभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमनः किमुक्तै भूयो विस्नवहि तव हि करुणा यावदुदित्यादहं तावद्देव प्रहितविविधात्र बलमितः पुर पुरक्लुप्ते पादे वरद तव नेष्यामि दिवसान् यदा शक्तिव्यक्तं नतिनुति निषेव विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते इति चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगचित्तिवर्णनं च कल्यतां मम पुरुष्वतावतीं कल्यते भवतुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्ट्यया तव सुतुष्टिमाप्नुयाम् दृढधादिभिर्यमैरां प्राप्लवादिनियमैश्च भाविताः कुर्महे धृढममीसुकासनं पङ्कजात्यमपि वा भवत्पराः तारमन्तरनु चिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्यास्य मे यास्महे भवतुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नसक्तः धारये मदिशना मुहुर्मुहुः तेन भक्तिरसमन्तराद्रितां देहं त्वं प्रबादितां उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुराट विस्फुटावयवभेदसुन्दरं तत्त्वपुः सुचिरशीलनावचात् अशमं मनसि चिन्तयामहे ध्यानरोगनिरतात्मताश्रयाः ध्यायतां सकलमूर्तिमेतृषीमुन्मिषन् मधुरता कृतात्मनां तान्त्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते तत्समास्वधनरूपिणीं स्थितिं तत्समाधिमयि वैश्वनायक आश्रिता पुनरत प्ररिच्युतौ आरवे महिष धारणादिकम् इत्थमप्यसन निर्बलोल्लसत्त्वत्परात्मसुख
कल्पितोत्सवाः मुग्धभक्तकुलमौलिताङ्गथा सञ्चरेम सुखनारदादिवते आदिवते तत्समाधिविजयेतु यः पुनर्मंशुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजशुनं सुषुम्नया समनैः लिङ्गतेऽहमि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकेतुमूर्तदस्सादमेव करणैर्निरीयते अग्निवासरवलक्षरक्षपक्षहै अग्निवासरलक्षरक्षपक्षहैरुद्रतायणादुषाददैवतेः त्रापितो रविपदं पवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितो व्यत आस्थितो समहरालये कथा केशवक्त्रदहनोष्मणात्यते ईयते भवतु पाश्रयस्य तां तदा अत्र यस्तदा वेद स पदमतः पुरैव वाम् तत्र वा तव पदे तवावसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरापि मुच्यते संविभित्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलत्यो महत्प्रकृतिसप्तकावृतेः तत्तदात्मकतया विसंसुखीयादिते पदनमावृतविभो अच्छिराधिकदिमि श्रुतिं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मगभवद्गुणोदयानुच्चरन्त चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं नाम अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुत्तविकृतौ तद्व्यागदायां लयं नो मृत्युच्च तथावृतं स समभून्नान्नो नाह्नो न रात्रे स्थितिः तत्रैकत्वमशिष्यता किल परानन्दप्रकाशात् प्रकाशात्मनाम् कालः कर्मगुणाश्च कालः कर्मगुणाश्च जीवनिवहा विश्वं च कार्यविभो लीलारतिमेयुषि त्वयि तथा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भो सत्यात्मना तिष्ठतां नो चेत् किञ्च गणप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च परातकालविगता वीक्षां शुश्रूषात्मिकाम् विप्राणे त्वयि सुक्षुभे त्रिभुवने भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः सत्या सह यक्रियां माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविधिवान् जीवोऽपि नैवापरः कालाधिप्रतितो प्रतिबोधिता भवता सञ्चोदिता स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पम्
अल्पमहमेत्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पभूतकं महमत्तत्त्वं महान् कल्वसौ सम्पुष्णं सम्पुष्टं त्रिगुणैस्तमोधिबहुलं विष्णो भवत्प्रेरणात् सोऽहं सत्त्रिगुणक्रमा त्रिविधताम् आसाद्य वैकारिको भूयस्तैजसमा तैजतामसा विधिभवन्नातेन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कमाच्यस्विनो वक्नेन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताग्रवृत्तन्वितं तच्छान्तःकरण विभोन् तव बलात् सत्त्वां स एवासृजत् जादत्तै च सतोऽध चेन्द्रियगणस्तत्सामदात् पुनः तन्मात्रं नपसो मरुत्पुरपते शब्दो जनित्वद्बलात् सप्ताव्योम ततः ससज्जितविभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतो महो दशरसं तोयं स गन्धं महीम् एवं माधव पूर्वकलनात् भूतकलनादाध्यायतान्मान्वितं भूतग्राममिमं स्वमेव भगवन् प्राकाशयस्नाम सा भगवन् प्राकाशयस्नाम स तामसात् ये ते भूतगणास्तदेन्द्रियगणा देवाश्च जाता पृथक् नोधे कुर्पुवनाण्डनिर्मितिविदौ देवैरपिस्तथा त्वम् त्वं नानाविधसुद्गतिर्नुतगुणस्तत्त्वान्यमुन्याविशन् चेष्टाशक्तिमुदीर्य नानित्तानि कटयन्नैरण्यमण्डव्यदाः अण्डं तत्खलु पूर्वसृष्टसलिले अधिष्ठन्दन् अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाह निर्भिन्दन्न कृताः सदुद्धतकद्रूपौ विराडाह्वयम् साहस्रैकरपादमूतनिवहैर्निःशेषजीवात्मको निर्पातोऽसि मरुत्पुराधिपसमरा समां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षष्ठं दशकं विराड्देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गदस्य पातालमीश तव पादतलौ वदन्ति पादोत्तदेशमपि देव रसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्गे जङ्गे तलातलमतो सुतलन्तजानु किञ्चोरुबाघयुगलौ विदलातले त्वे क्षोणीतलं जगनमं परमङ्गनाभिर्वक्षत्रचक्रनिलयस्तव चक्रपाणे भीवामहस्तव मुगं च जनस्तपस्तु हालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अप्यन्यये निबन्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवकणास्तव केशपाशा उल्लासि चिल्लियुगलं गृहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्र
सवितासि नेत्रे निक्षेष निःशेष विश्वरचना च कटाक्षमोक्ष कर्णौ धिशो च विद्युगलं तव नासिके त्वे लोपत्रपे च भगवन्नत्रोत्र रोष्टौ तारागणाच्छदसना समनश्च दंश्राम् मायाविलासहसितं स्वसितं समीरो जिह्वा जलं वसनमेष च कुन्तभक्तिः भक्तिः सिद्धादयस्वरगणामुकरन्ध्रमग्निः देवाभुदास्तनयुगं तव धर्मदेव दृष्टन्तधर्म इह देव मनःसुधांसुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिसमुद्रनिवहावसनन्तु शक्ते ये क्षेफ प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणापदयोन्यकास्ते हस्त्युष्ट्रसैन्दवमुगौ गमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहुः चारूरुयुग्मचरणं करुणाम्बुदेथे संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणो स्थितिकुलानि शैलाः नाट्यः सरित्समुदयस्तरवच्चरोम जीयाधितं तरवत्तरोम धीयादिदौ वपुरनिर्वचनीयमामि च ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसान समये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयादिव नमोऽस्तु निरुन्दिरोगान् श्रीमन्नारायणीये विराट देहस्य जगतात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयं सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देवचतुश्चदात्मकजगद्रूपेण जातः पुनः एवं चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योत्वं खलु सत्यलोकनिलये जातोऽसि तात स्वयं यं संसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूस्फीतरजो विकारविकसन्नाना विसृक्राश्रसः सोऽयं विश्वविसर्गतद्धहृदयः सम्भत्स्यमान स्वयं भूतं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावद्वं जगतां पते तपतपेत्येवं हि वैहायसी वाणी मे नमचित्रवस्रतिसुगां पूर्वं स्तपः प्रेरणाम् कोऽसौ मामवदत्तु मम नितिजला पूर्णे जगन्मण्डले तीक्षुवीक्ष्य किमप्यनीक्षितवता वाक्यातमुत्पत्स्यता दिव्यं वक्ष समश्रमात तपसा तेन त्वमाराधितः आराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते पादे च गत्यो बहिः योगक्रोधविमोहसात्मसमुखा भावास्तु दूरं कदाः सान्द्रानन्दजरीस यत्र परमज्योतिप्रकाशात्मके तत्ते तामविभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावधात द्विदिशो
आवादतादृचिशो नानाभूषणरत्नदीपिते सदो राजद्विमानालय भक्तिप्राप्त तदा विधोन्नतपथा दिव्यन्ति दिव्या जनाः तत्ते दामनिरस्त सर्वसमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभि जनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृत्यगात्रलदया विद्योदिता चान्धरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्म्यल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवा दत्ते पदं देहि मे तत्रैवं प्रतिदर्चिते निजपते रत्नासनात्यासितं भास्वत्कोटिलसत्क्रे किरीटकटकात्यकल्पद्विभ्राकृति श्रीवत्साङ्गितमातकौस्तुभवनेच्छायारुणं कारणं विश्वेशां तव रूपमैक्षतवितिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमल कोमलरुचि चक्रेण चक्रन्धिषामारुण्वानमुधरमन्दहसितस्यन्धः प्रसन्नाननं राजत्कर्मगदारि पङ्कज कम्बुगचारि पङ्कजधर श्रीमत्पूजामण्डलं षष्ठुस्तुष्टिकरं वपुस्तव विभो मत्रोगमुद्वासयेत् दृष्ट्वा सम्पृदसम्प्रमः कमलभूस्त्वत्पादपादोरुहे हर्षावेशवशं वतो निपतितप्रीत्या कृतार्तिभवन् ज्ञानास्येव मनीषमवविभो ज्ञानं तथा बाधय द्वैधाद्वैतपवत्सरूपपरम् इत्याचष्टतं ध्वां भजे आताम्रे चरणे विनम्रततमं हस्तेन हस्ते स्पृशन् भूदस्ते भविता न सर्गविरिबन्धोऽपि संज्ञायते इत्थभाषगिरं प्रदोष्य नितरा तच्चित्तभूतस्वयं श्रुतौ श्रुतौ तं समुधैरजः स भगवन् उल्लासयोल्लादताम् इति श्रीमन्नारायणीयम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्ब्रह्माभूयस्त्वत्तरमाप्यवेदान् सृष्टिचक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि धावन्मिदाचरजनैर्बहुशो निधाय नित्रात्यसौ त्वयि निलीय समं स्वरिष्टै नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहन्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राब्रह्मकल्पजनुषां च परायुषान्तो शुद्धप्रबोधनसमावस्थितदा विसृष्टे पञ्चाच्च तप्मद् पञ्चाशदब्दमधुना स्वययोर्ध
मधुना स्वययोथरूपम् एकं परात्मनिवृतः ये वर्तते सौ दन्त्रान्त्यधा तद्रान्त्यरात्रिजनितान् कथयामि भूमन् पञ्चात् पश्चाद्धिनावतरणे च भवद्विलासान् दिनावसानेत सरोजयोनि सुक्षुभिति कामस्त्वयि निविल्येम् जगन्ति सद्वद जठरं समेयुः तथेदमेकार्णवमास विश्वं तवैव वेशे फणिराजितेशे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवं करो गणं स्वरूपः प्रयोगनिद्रा परिमाधृतात्मा कालाख्यशान्तिं प्रलयावसाने प्रबोधयेत्यादि सदा किलाधौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जैवदाम्नां चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिप्रथमप्रबुद्धा प्रबोधयत्वां किल विश्वनादम् व्यनाद विभूत्य सत्त्वं जलगर्भसायिन् विलोक्य लोकानखिलान् प्रवीणान् तेष्वेव सूक्ष्मात्मदया निजन्तः स्थितेषु विश्वेषु तथा दृष्टिं ततस्त्वदीया दयिनाभिरन्ध्रा उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषयदातमाला संक्षेपरूपं मुकुलायमानं तदेतदम्बोरुह कुट्मलन्ते गले परातोयपदे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वाधामभिद्भान्दमलान्यकृन्तते सम्पुल्लपत्रे नितराम् सम्पुल्लपत्रे नितरां विचित्रे नितरां विचित्रे तस्मिन् भवद्भिर्धृते सरोजे सपद्मजन्माभिधिराविरासीत् स्वयं प्रबुद्धा किल देवराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्थापितपद्म योनिः अनन्तभूमा मम रोगराशिः निरुन्धिवादालयवास विष्णो श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते श्रीमन्नारायणीयम् अथ नवमं दशकं जगत्सृष्टिवर्णनम् तस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितवम्बुदावुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रदिदिन् स्वविवृताननं चतुर्वदनतामगादिगदष्टकृष्टभुजा दुष्टं भुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयदवन्तनुन्तु नालोकयन् क एष कमलोधरे महति निःसहायोक्ष्यहं कुतस्विदिथमम्बुजं समनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चय सकलु नालरन्त्रात्मना स्वयोगबलविद्यया समवरूढान् प्ररूढावान् प्रौढति त्वदीयमतिमोहनतु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगोमार्गयन् प्रयस्य तदवस्थं किमपि नैव सन्धृष्टवान् निवृत्य कमलोधरे सुखनिष्णन एकाग्रधीः समाधिबलमादते
समाधिबलमादते भवल भवदनुग्रहैगाग्रही सदेन परिवत्सरैर्धृतसमाधिबन्तोल्लसत् प्रबोधविचक्रीकृतसकलु पद्मिनी सम्भवः अदृष्टशरमद्भुतं तव हि रूपमन्ददृशा भागाश्रयम् किरीटमुक्रो किरीटमुकुटोल्लसत्कटकहारकेयूरायुक्मणे स्फुरितमेकलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं कलदलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रशुरवैभव श्रीपते हरे जय जय प्रभो पदमुक्षैक्षिदिष्ट्याधृशोः कुरुष्व धियामगमे भुवननिर्मितौ कर्मटां नीतिद्रुहिणवर्णितौ स्वगुणभं हिमा पाहि माम् सबस्वपुवनत्रयी रसनदक्षतामदक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवद्दखिलासधनी मयि च भक्तित्रयुत्कटा इत्युदिदेर्यक्राम तथा मुदितच्चेतसंवेदसम् सतङ्कृतस्पाद ततः सकलु दिव्यसंवत्सरान् अवाप्य सदभूफलं मदिबलं स पूर्वादिगम् उदीक्ष किल कम्पितं भयसि पङ्कजं वायुना भवद्बलविजृम्भित भवन पादसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्य भुवनत्रयीं प्रवृते प्रजानिर्मितौ तथाविधः कृपापरो कृममृत्प्राधीश्वरः त्वमासु परिपाहि मां कृतयोक्षितैरीक्षितैः श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्तितबलोदभवत्प्रसादात् अम्भोजयोनिरसुजत् किल जीवदेहान् स्थास्नोनि भूरु हस्तोनि भूरुहमयानि तथा निरश्चां जातिमनुष्यं निवहानपि देवभेदान् मध्याग्रहासि मितिप्रागविकोपभीतिः अज्ञानवृत्तमिति पञ्चवितां सृष्ट्वा उत्तामतामसपदातविदानधूनः तेनेध्वय्यचरण स्मरणं विशुद्धेः तावत् ससज्जमनसा सनकं सनन्तं भूयः सनातनमुनिं सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिगा जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्दते स्तोष्य भ्रूमत्यदो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च विरुञ्चेत्यादौ सुरोदखिल तेन सरुद्रनामाम् वयतया च निभिन्नरूपं रुद्रौ विधाय दयिता वनिताशदत्वा तावन्त्यदत्त च पदानि प्रशुण्णः प्रजा विरचनाय चतसादरन्तम्
रुद्राभिसृष्टभयदा कृतिरुद्रसं रुद्रसङ्गसम्पूर्यमाण भवनोत्रयभीतचेताः मामाप्रजाः सुजतपश्चरमङ्गलाये वाचष्टतां कमलभुवो भवदीरितात्माम् तस्यात निर्सत्यात सद्गरस तस्यात सद्गरसिकस्य मरीचिरत्रीं तत्राङ्गिरा कृतमुनिः पुलः पुहस्त्यः अहाम् अङ्गादजायत भृगुषु अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदच्च भगवन् भवदङ्घ्रिदासः सः धर्मातिकानभिसृजन्नदखन्ममञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकधक्षमुखैस्तनूजैः उद्बोधितच्च विररामतमो विमुञ्चन् वेदान् निवहानपि सर्वविद्या कुर्वन् निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिताय ससर्गवृत्तिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन् उपायमतदेह्यमजो विभज्य स्त्रीपुंसभावमभजन्मनु तत्त्वधूप्यां ताभ्यां च मानुषकुलानि विवदत्यं सत्त्वम् विवदन्स्य तत्त्वम् गोविन्दमारुदपुराधिपरुन्धिरोगाम् श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते श्रीमन्नारायणीये एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपो हिरण्याक्षोतिवर्णनं च हिरण्योपत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवति लोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञने श्रेयसखनानद्योद्यैः अनेकवापि मणिमन्दिरेश्च अनोपमन्तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्वक्ष्याः भवद्भिदृक्षून् भवनविवुक्षून् भवनविवुक्षून् देशांसि चत्ते पदमापकोपः त्वां सत्थौ जयस्तान् विजयोऽप्यरुन्धां देशां सचित्ते पदमापकोपः सर्वं भवत्प्रेरणभैरणजैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् द्वैत्यगतिं भजेदम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नो इति नेम सुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्भुजाक्ष खगेक्षरं सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्यां प्रसाद्यगीर्भिः स्तुवतो मुनीन्द्रान् अनन्यनाथवथ पार्श्वतोधौ संरभ्य योगेन भ्रीमाम् उपेतमित्याथक कृपन्त्यगादिः
पत्यातकृपन्यद्घादिः त्वदीयभृत्या वतकाश्च पातौ सुरारवीरा विदितौ जितौ द्वौ सन्ध्या समुत्पादक कष्टनष्पादनकष्टचेष्टौ समौ च सुलोकस्य समाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः पुरो हिरण्याक्षहिति प्रतीतः उभौ भवन्नाथमशेषलोकम् निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तदिवैरी भवत्प्रिया क्षमं तदिलोभ्निज निमज्य चचार गद्वान् दिनवदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामन् गशेव गवेशयं स्वां भक्तैकदृश्य सकृत्पानिधे त्वं निरुन्धिरोगान् मरुदालयेश श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं हिरण्यकशिपु हिरण्याक्षोपत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युत्तारवर्णनं च स्वायम्भुवो मनुरथो शीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् शिष्टारमापशरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रदासृजति मत्यभिनिर्निमग्नाः स्थानं सरोजभवकल्पयत् तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भूः अम्बोरुहाक्ष तव पादयुगौ यचिन्तेत् हा हा विभो जलमहं न्यभिपं पुरस्ताद् अद्यापि मज्जति मही किमहं करोमि इत्तन्त्वधङ्घ्रियुगलौ शरणय्यतोऽस्य नासापुटात् समभवं शिशुकोलरूपीम् अङ्गुष्टमात्रवपुरत्पतितः पुरस्तात् भूयोऽथ कम्भिसदृशः समुजम्भसाश्चास्त्वम् अभ्रे तथाविधमदेश्य भवन्तमुच्यै विश्वस्तरो विधिरगात् सह सूनुभिस्वैः कोसा विचिन्त्य महिता तिरुत्थिते मे नासापुटात् किमु भवेत् रजिस्यमाया इत्थं विचिन्त्य यदि धातरिषे शैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरं तं ते निदामुपकर्ण्य जनस्तपस्थाः यस्य सत्यास्थिताश्च मनुयो नुनुबुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिमाद्य भूयः तोयाश्चयौ विपुलमोतिरवातरस्त्वम् ऊर्ध्वप्रसारपरिधूम्रविधूतरो मा प्रोक्षिप्तवालाधिरवाङ्व घोरघोणः तूर्णिप्रदीर्णजगतः परिधूर्णदं दक्ष्णां स्तोत्रोन्मुनेन च
शिशिरयन्नवतोरतस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यतिमिङ्गिलकुलं कलुषोऽमिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्यन् मगवेश्य कस्त्वम् सृष्टाथर्दस्येत तस्येतकेन रसातलान्ते सवेशितान् झटिति कूटकिटीर्विभो त्वम् आपातु कानविगणय्य सुरारिखेटान् दंशाकुरेण वसुधा मददाः सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्गितसवा जीवाधिकपीवरात्मा उद्धूदर्घोरमत्सलिलाब्जलधेरुर्दञ्जनि क्रीडावराहवपुरेश्वर पाहि रोगात् इति श्रीनारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवर्णनं हिरण्याक्षवरवर्णनम् हिरण्याक्षं तावद्वरद भवतन्वेषणपरं चरन्तं सावत्ते पयसि पयसि निज जङ्गमापरिमिते भवद्भक्तो गत्वा कपटपटुधीर् नारद भूनिः शनैरुचे नन्दन्दनुजमविनिद्धंस्तव बलम् समायावि विष्णोर्हरति भयतीयां वसुमतीं प्रभो कष्टं किमितमिति तेनाभिगदितः नदन् क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्राप्य धरणिधरमु मधुन्तमुदखात् अहो आरण्योऽयं मृग इति सह सन्तं बहुतरैः दुरुक्तैर्विद्यन्तन्दिति सुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंश्रा शिरसि चकितान् स्वेन महसा पयोदाबाधाय युङ्क्त्वा मृधविधौ ददापाणौ दैत्ये त्वमपि हि गृहीत्योन्नतगतः नियुद्धेन क्रीडन् घटघटरवोत् कृष्टवियतां रणो लोकौत्सक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सन्ध्या प्रथममिति धारा जगदिशे गदोन्मध्ये तस्मिन् तव खलु गदायान् जितिभुवः गदोधाता भूमौ झटिति पतिता यमः भूः मृतुस्मेरास्य स्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि न ददानोरुषिषे ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजतेत् स्वयिच्छिन्द्यत्तेन करकलितचक्रप्रहरणात् समारुष्टो मृष्ट्या स खलु धंस्वां समतनोत् गलन्माये माया स्वयि किल जगन्
मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपोतनविधुते ततो माया चक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रहितिभिरभिघ्नरन्तमसुरं विघ्नन्तमसुरं स्वभाताङ्कुष्ठेन श्रवणपदमे मूले विरदत विरवधीः निरवधिः महाकायः सोऽयं तव चरणपादप्रमथिताः गलद्रक्तो वक्त्रादपद तदभिश्लाघितहतिः तदा त्वामुद्यामप्रमदभर विद्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नद्वरतनुम् सचिन्दो रोमस्वामि कुशन चक्षुषि सुत चतुर्होतारुङ्गौ मृगतिवदने चोदरयिडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च तमसा छमसाह विभो सोमो वीर्यौ वरदगलदेषु युपसदः मुनीन्द्र इत्यादिस्तवनपु तवनमुखैरोर्मोदितमनाः महेयस्यामृत्या विमलतरकीर्त्या च विलसन् स्वदीष्ण्यं सम्प्राप्तः सकलः सविहारि मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रिसुर समनुस्मृततावकाङ्घ्रिसुयुग्मः समनुपङ्कजसम्भवाङ्मजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कद्दमाख्यः द्रुहिणच्छाय विभस्तदीयवाच धृतः सर्गरसो निसर्गरम्यं भगवन् स्वामयुतौ समाशिषेवे गरुडोपरि कालमेघखम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ वैभोगत्वं वपुराविष्कुरुषे स्म खद्दमाय सुगते पुलकावृताय तस्मै मनु मनुपुत्रीन्धयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह निर्गतो भूः समुनश्चतरूपया महिष्यां गुणवत्या सुतया च देवहूत्या नारदोपतिष्ठैः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतान् च देवहूतिं तरुणेतरत्नमवाप्य कद्दमोऽसौ भवदर्चने निवृत्तोऽपि तस्यां धृतशुश्रूषणया दधौ प्रसादं स पुनस्त्वदुपासनप्रभावात् थयिता कामकृते कृते विमाने
वनिताकुलेन सकुलो नवात्मा यवः व्यहरद्वेपपथेषु देवहूत्यां शत शतवक्षमथौ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितान्ता हितकृत्य कृत्वजननोत्सुकोऽन्यवात्स्येत् निजभर्तृभिराभवन्नेषेवा निरतायामथ देवहूत्यां कपिलत्वमजायथा जनानां प्रथयिष्यन् प्रमात्य तत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुद्दाभिशन् जनन्यै कपिलात्मकवायुमन्दिरेश वत त्वरितन्त्वं परिपाहि मां गतौघात् इति श्रीमन्नारायणीये कापिलोपाध्यायनाम चतुर्दशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते श्रीमन्नारायणीयं पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता भन्तकृत्तेष्वसक्ता त्वमृत तमुतकृत तकृदुपरुन्दे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः महदहङ्काराश्च मात्राश्च भूतान्यपि हृदयपि दसाक्षी पुरुषः पञ्चविंशः इति विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः प्रकृतिगतं गुणौघैर्नाज्य नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तं तद्गणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः विमलमतिरुतात्तौ रासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषणाद्युधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः मम गुणगणलीला कन्नैः कीर्तिनाद्यैः मयि सुरसरिद्दोह प्रख्य चित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्यो स्त्री कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः अहः बहुलहिंसा सञ्चितात्यै कुटुम्बं प्रतिदिनमनुपुष्णन् श्रीजितो बाललालीं विशति हि गृहसप्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः युवति जठरखिन्नो जातबोधोऽप्यकाने काण्डे प्रसवगलितबोध पीडयोल्लसद्य बाल्यम् पीडयोल्लङ्घ्य बाल्यं पुनरपि वभत मुह्याद्येव दारुत्यकाले कपिलमनुरिति त्वं देवहूत्यैन्यगाधीः पितृसुरगणव्याजीं धार्मिको यो
नित्यः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तूदपत्थार्थम् कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः इति वेद्या देवहे देवहूतिं कृतनुतिमनुग्रहं त्वं गतो योगि सङ्घैः विमलमुतिरतासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे दीच्यां परमकिमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभवविनेत्रीं सर्वकामोपनेत्रीं तदसि खलु दृढं त्वं तद्विधूयामयान्वे गुरुपवनपुरेश त्वय्युपादयत्स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते यस् भगिनि